अभिवादये अयमहमस्मि तेजप्रकाशः अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। संसदः प्राविड्सत्रस्य चतुर्थः सप्ताहः अद्य प्रभृति समारभते। संसदः उभयोः सदनयोः महत्त्वाधायि विधेयकानि प्रस्तोतुं सन्ति सूचीबद्धानि। तावल्लोकसभायाम् अद्य ऐषमः ट्रिब्यूनल् सुधार इति विधेयकं समेत्य 4 महत्त्वाधायि विधेयकानि प्रस्तुतानि करिष्यन्ते। झारखण्डराज्ये छात्रप्रदर्शनपरम् आन्दोलनं तीव्रीभूतम्। अद्य विधानसभायाः समावरणाय सन्ति सज्जताः। प्रदर्शनस्थले छात्राणाम् एकत्रीकरणं समारब्धम्। राजधान्यां रांचीनगर्यां समेधिता अस्ति तावत् सुरक्षा व्यवस्था। प्रधानमंत्री नरेंद्र मोदी राष्ट्रमंडल क्रीडासु पदक विजेतृ क्रीडकान् सम्मिलितवान्। भव्य प्रदर्शनकर्तृभ्यः क्रीडकेभ्यः संश्रुतस्तेषाम् अनुभवः। तेन कथितं यत् क्रीडकानां भद्रतर प्रदर्शनेन संवर्धितः अस्ति देशगौरवः। पश्चिमैशिया क्षेत्रे हूती संघटनस्य सऊदी अरब देशस्य च मिथः संघर्षः प्रवर्धमानः। हूती संघटनेन सऊदी अरामको रिफाइनरी इत्येतस्मिन् आक्रमणं कृतम्। अनेन हि मार्गेण गमनागमनं प्रभावितं भवितुं समर्हति। विश्व जैवइन्धन दिवसः अद्य अस्ति तावत्। ऊर्जा समाह्वानानि संविरुध्य बायोफ्यूल इत्येषः एव योग्यः विकल्पः। प्रधानमन्त्रिणः नेतृत्वे समारब्धायां वैश्विक बायोफ्यूल संयुत्याम् एतावता 34 देशाः संघटिताः सन्ति। अथ वार्ताः सविस्तरम्। राष्ट्रमंडल क्रीडासु पदक विजेतृ क्रीडकान् सम्मिल्य प्रधानमंत्री नरेंद्र मोदी तेषाम् उत्साह संवर्धनं विहितवान्। ग्लासगो इत्यत्र आयोजितासु ऐषमः राष्ट्रमंडल क्रीडासु भारतेन 39 संख्याकानि पदकानि समर्जितानि। पदकतालिकायां भारतं चतुर्थस्थाने अवर्तत। भारतीय क्रीडकैः 13 स्वर्णपदकानि, 17 रजतपदकानि, 9 कांस्यपदकानि च विजितानि। ऐषमः राष्ट्रमंडल क्रीडासु मुष्टामुष्टिस्पर्धायां भारतीय क्रीडकानां प्रदर्शनम् उत्तमं स्थितम्। भारतेन एतस्मिन् क्रीडावर्गे 7 स्वर्णपदकानि, 3 रजतपदकानि च समर्जितानि इति। हेलो फ्रेंड्स, दिस इज साक्षी चौधरी। आज हम सब कॉमनवेल्थ गेम्स मेडलिस्ट को हमारे ऑनरेबल PM सर ने बुलाया है और हमें बहुत ही प्राउड फील हो रहा है इस बात पर। हमें इनसे मिलके बहुत ही अच्छा लगा। ये बहुत ही हम्बल है। सर आप कुछ बोले। जो खेलेगा वो खिलेगा। ऑलवेज चीयर फॉर भारत। भारत माता की जय। भारत माता की जय। भारत माता की जय। क्रीडकान् सम्मिल्य प्रधानमंत्री तत्र क्रमे X इति संचारपटले कतिपयानि चित्राणि प्रकाशितवान्। असौ तत्र विलिखितवान् यत् लोककल्याणमार्गस्थिते निवासे ऐषमः राष्ट्रमंडल क्रीडासु पदकविजेतॄणाम् आतिथ्यं विधाय अत्यन्तं प्रसन्नताम् अनुभवामि। क्रीडावधौ जातान् तदीयान् अनुभवान् अहं श्रुतवान्। तैः सर्वैः अपि उत्कृष्टं प्रदर्शनं विधाय देशस्य मानवर्धनं कृतमस्ति। एतेषां सफलता अनेकान् युवकान् प्रेरयेत् इति। संसदः प्राविड् सत्रस्य चतुर्थसप्ताहः अद्य प्रभृति समारभते। संसदः उभयोः सदनयोः महत्त्वाधायि विधेयकानि प्रस्तोतुं सूचीबद्धानि सन्ति। तावल्लोकसभायाम् अद्य 4 महत्त्वाधायि विधेयकानि प्रस्तुतानि करिष्यन्ते। एतेषु संविधानस्य प्रथमायाम् अनुसूच्यां संशोधनं प्रकृत्य ऐषमः केरलस्य नाम परिवर्त्य केरलम् इति विधेयकं केन्द्रीय गृहमन्त्री अमित शाह प्रस्तोष्यति। ऐषमः ट्रिब्यूनल सुधार इति विधेयकं विधिमन्त्री अर्जुनराम मेघवालः लोकसभायां प्रस्तोष्यति। यस्य उद्देश्यं विशिष्ट न्यायालयेषु नियुक्तिसेवापणैः सम्बद्धव्यवस्थासु पारदर्शितां विधातुम् अस्ति। ऐषमः खनिज विकास विनियमन संशोधन विधेयकं राष्ट्रीय सहकारिता विकास निगम संशोधन विधेयकं च अपि लोकसभायां प्रस्तोष्यते। एभिः विधेयकैः प्रशासनिक परिष्कार पारदर्शिता खनन क्षेत्र सहकारिता व्यवस्थाभिः
सम्बद्धप्रावधानेषु परिष्काराय प्रस्तावः वर्तते। इमानि विधेयकानि विभिन्नक्षेत्रैः सम्बद्धविशिष्टपरिष्कारं ब्रुवन्ति। तावद् विधेयकेषु सदने चर्चा विधायी प्रक्रिया कियती स्यात् तद्दृष्टिपथि एव अस्मद्भवतु। केन्द्रीय गृहमंत्री अमित शाह पुदुचेरी केन्द्रशासित प्रदेशस्य आरक्षिबलाय प्रेसिडेंट्स कलर इति सम्माननं प्रदत्तवान्। गोरिमेडु स्थिते पुदुचेरी सशस्त्रारक्षि प्राङ्गणे आयोजिते आधिकारिकसमारोहे तेन इदं सम्माननम् आरक्षिबलाय समर्पितम्। एतस्मिन् अवसरे उपराज्यपालः के कैलाशनाथन्, मुख्यमंत्री एन रंगासामी, आरक्षि महानिदेशक पतासीना शालिनी सिंह इत्येतैः सह अनेके गणमान्याः तत्र उपस्थिताः अभवन्। अवधेयमस्ति यत् कस्यापि सैन्यैककस्य राज्यस्य केन्द्रशासित प्रदेशस्य वा आरक्षिभ्यः उत्कृष्टसेवायै अनुशासनाय विशिष्टोपलब्धये च इदम् उच्चतमं सम्माननं प्रदीयते। अतः प्राग् अधुना यावत् भारतीय नौसैन्य तटरक्षकबलयोः अथ विभिन्नराज्यानाम् आरक्षिविभागेभ्यः अपि एतत् सम्माननं प्राप्तमस्ति। तत्र कार्यक्रमे गृहमन्त्री उक्तवान् यत् केन्द्रप्रशासनेन आङ्ग्लप्रशासनकाले सिद्धां दण्डसंहितां परिवर्त्य तिस्रः नवीनाः भारतीयन्यायसंहिताः निर्मिताः सन्ति, याः प्रौद्योगिकी समयबद्धता पारदर्शितानां त्रिषु प्रमुखस्तम्भेषु सन्ति। अंग्रेजों के बनाई हुई दंड संहिता को बदलकर 3 भारतीय न्याय संहिताओं को लागू किया है। ये तीनों न्याय संहिताएं टेक्नोलॉजी, टाइमलाइन और ट्रस्ट, ये 3 पिलर पर खड़ी की गई है। तत्र गृहमंत्री उक्तवान् यत् प्रधानमंत्री नरेंद्र मोदिनः नेतृत्वे केन्द्रप्रशासनं केन्द्रशासितप्रदेशानां विकासाय सर्वदा जागरूकं स्थितमस्ति। एतदन्तर्गतम् एव पुडुचेरी विकासाय अनेकानि विशिष्टानि कार्याणि विहितानि सन्ति। झारखंड राज्ये नियुक्तिपरीक्षासु भ्रष्टाचारितां प्रश्नपत्रस्य पूर्वं प्रकटीकरणं च विरुध्य छात्रान्दोलनं प्रवर्तमानमस्ति। तावत् अद्य छात्रैः विधानसभायाः आवरणाय समुद्घोषितमस्ति। राज्यस्य विभिन्नजनपदेभ्यः बृहत्संख्याकाः छात्राः रांची नगरस्य जयपाल सिंह मुंडा इति प्राङ्गणे एकत्रिताः सन्ति, यत्र अनेके छात्राः रात्रिव्ययं परिसरे एव कृतवन्तः। तेषां वक्तव्यमस्ति यत् ते स्वप्रमुखाभियाचनानां पूर्तौ यावत् आन्दोलनं करिष्यन्ति तत्रैव राज्यप्रशासनस्य कथनमस्ति यत् छात्राणाम् अनेकानि प्रमुखानि अभियाचनानि स्वीकृतानि सन्ति, अथ प्रशासनेन छात्राणाम् आन्दोलनप्रदर्शनस्य समाप्तये अपि अभ्यर्थना विहिता अस्ति। जम्मूकश्मीरे सद्यः वृष्टेः कारणात् अगस्त मासस्य 9 दिनाङ्कतः अर्थात् ह्यः प्रभृति पहलगाम बालटालयोः उभयोरपि मार्गयोः अमरनाथ यात्रा स्थगिता अभवत्। यात्रावरोधस्य निर्णयः मार्गयोः वर्तमानस्थितिम् अथ ऋतुविज्ञानविभागस्य पूर्वानुमानसूचनां च ध्यात्वा गृहीतः अस्ति। रामबनजनपदस्य कश्मीरस्य च केषुचित् क्षेत्रेषु वृष्टेः प्रतिकूलवातावरणस्य च कारणात् सुरक्षावशात् जम्मूस्थस्य भगवतीनगरस्थितात् शिबिरात् किमपि यात्रिणां नूतनं समूहं तत्र गन्तुं नानुमतमस्ति। एतदवधौ पवित्रगुहायां दर्शनं विधाय बालटालस्थितशिबिरस्थाय 2012 तीर्थयात्रिणां 28तमाय समूहाय 44 वाहनानां गणेन जम्मूदिशं प्रति गन्तुम् अनुमतिः प्रदत्ता। वातावरणस्य अनुकूले सति यात्रारम्भस्य निर्णयः पुनर्स्यात्। मन्त्रिमण्डलस्य नियुक्तिसमित्या प्रवर्तननिदेशालयस्य निदेशकस्य राहुलनवीनस्य कार्यकालः 1 वर्षार्थम् अभिवर्धितः। कार्मिकप्रशिक्षणविभागीयेन सचिवालयेन प्रकाशितायाः सूचनायाः अनुसारं भारतीयराजस्वसेवाधिकारिणः राहुलनवीनस्य प्रवर्तननिदेशकत्वेन कार्यकालः ऐषमः अगस्त मासस्य 13 दिनाङ्कात् 1 वर्षार्थम् अभिवृद्धः। तदनुसारं 27-2000 अगस्त मासस्य 13 दिनाङ्कं यावत् असौ निदेशकः स्यात्। एषः आदेशः राजस्वविभागस्य सचिवाय अरविन्द श्रीवास्तवाय प्रेषितः वर्तते। संज्ञानार्थं
प्रतिलिपिः प्रधानमंत्री कार्यालये मंत्रिमंडल सचिवालये चापि प्रेषिता वर्तते। देशस्य राजधान्यां प्रप्रथमवारं दिल्ली गौरव सम्मान समारोहस्य आयोजनं समभवत्। अत्र हि शिक्षा, कला, संस्कृति, चिकित्सा, पत्रकारिता प्रविधि समाजसेवादि क्षेत्रेषु कार्यरताः 31 जनाः सम्मानिताः अभवन्। प्रधानमंत्री संग्रहालय परिसरे आयोजिते एतस्मिन् कार्यक्रमे केन्द्रीय विधि न्याय मंत्री अर्जुन राम मेघवालः, पूर्व केन्द्रीय मंत्री डॉक्टर रमेश पोखरियालः, राजस्थान राज्यस्य च पूर्व राज्यपालः कलराज मिश्रश्च उपस्थिताः अभवन्। एतस्मिन् अवसरे अर्जुन राम मेघवालः उक्तवान् यत् दिल्ल्याः प्रतिभासम्पन्नानां सम्माननम् अतिश्लाघ्यम् अनुकरणीयं च वर्तते। एतैः प्रतिभासम्पन्नैः स्वीयकार्यक्षेत्रे विशिष्टकार्यं समाचर्य दिल्ल्याः मानम् अभिवर्धम् अस्ति। विश्व जैवेन्धन दिवसः अद्य समाचर्यते। तावद्वस्तुतः ऊर्जा समाह्वानानि विरुध्य बायोफ्यूल इति एषः एव योग्यः विकल्पः इति तज्ज्ञानां कथनमस्ति। प्रधानमन्त्रिणः नेतृत्वे समारब्धायां वैश्विक बायोफ्यूल इति संयुत्याम् एतावता 34 देशाः संघटिताः इति ज्ञातव्यः विषयः। पश्चिमैशिया क्षेत्रे संघर्षः प्रवर्तमानः। एतस्मिन् संघर्षक्रमे सऊदी अरब देशस्य, यमन देशस्य च हूती इत्येतेषु पुनः संघर्षः तीव्रीभूतः दृश्यते। रविवासरे ईरान देशेन सह सम्मिल्य कार्यं कर्तृभिः यमन देशस्य हूती इत्येतैः सऊदी अरामको इत्येतस्य जाज़ान रिफाइनरी इति परिष्करणी समाक्रान्ता। घटनायां कश्चित् व्रणितः इत्येवं सूचना नास्ति। अधिकारिभिः घटनानिरीक्षणं विधीयते। एतदाक्रमणम् एवं विधे समये अस्ति यदा सऊदी अरब देशः सद्यः एव तुर्कीये, पाकिस्तान इत्येताभ्यां सम्मिल्य विशिष्टरक्षासन्धिं कृतवान्। एतस्य अनुसारं त्रिषु देशेषु कस्मिंश्चित् एकस्मिन् देशे सशस्त्रम् आक्रमणं देशत्रये स्वीकरिष्यते। हूती सैन्यप्रवक्ता याह्या सरी इत्यसौ सबलं प्रतिपादितवान् यत् ड्रोन् इत्येतस्य प्रयोगपुरस्सरं प्रक्षेप्यास्त्रैः अपि आक्रमणं विहितमस्ति। श्रावण द्वितीयः ऐषमः श्रावणमासस्य द्वितीयः सोमवासरः अद्य वर्तते। देशस्य विभिन्नेषु शिवालयेषु हर हर महादेव इत्युद्घोषाः श्रूयमाणाः वर्तन्ते। शिवभक्ताः शिवमन्दिरेषु शुक्लयजुर्वेदीयैः मन्त्रैः भगवतः शिवस्य जलाभिषेकं कुर्वन्तः सन्ति। सहैव बिल्वपत्राणि दुग्धं च समर्पयन्ति। श्रावणमासः भगवते शिवाय समर्पितः पवित्रः मासः वर्तते। एतस्मिन् श्रावणमासे सोमवासरस्य व्रतस्य अथ पूजार्चनायाः विशेषं महत्त्वम् अस्ति। एतेन सह एव उत्तरप्रदेशोत्तराखण्डतः दिल्लीं यावत् शिवदर्शन तत्परेभ्यः यात्रिकेभ्यः दृढा सुरक्षाव्यवस्था प्रशासनेन विहिता अस्ति। शुभावसरे एतस्मिन् शिवालयेषु भक्तानां विशेषसम्मर्दः दृश्यते। जल्दी करो भैया, थोड़ा जल्दी करके भाई, थोड़ा जल्दी करके। हाँ बाबू, एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।